ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 11 पाठः गतपाठः प्रवृत्तः। अस्मिन् 11 पाठे तत्र सर्वादौ वयं मितनखे च इति सूत्रं पठितवन्तः। मित अपि च नख इति उपपदे सति कर्मण्युपपदे सति पचधातोः खश् प्रत्ययः भवति इति उदाहरणं दृष्टं। मितं पचा इति अर्थः दृष्टः। मितं पचा ब्राह्मणी मितं पचा यवागुः इति अर्थद्वयं दृष्टं। मितं पचा यवागुः इत्यत्र पचिः तापवाची भवति इति तत्र उक्तम्। ततः विध्वरुषोस्तुदः इति सूत्रम् अस्माभिः अग्रे पठितम्। विधु अरुष् इति उपपदद्वये तुदधातोः खश् प्रत्ययः भवति। विधुन् तुदः इति रूपं सिद्धं भवति। मुमीकृतसंयोगान्तलोपे सति रूपम् इदं सिद्ध्यति। अरुन् तुदः इति च रूपान्तरं भवति। मुमि संयोगान्तलोपविषयः तु अरुन् तुदः इत्येतस्य कृते उक्तः। ततः असूर्यललाटयोर्दृशितपोः इति सूत्रं पठितम्। असूर्य इति ललाट इति च उपपदे सति क्रमशः यथासङ्ख्यं दृशतप इति आभ्यां धातुभ्यां खश् इति प्रत्ययः भवति। असूर्यम् इत्यत्र तु असूर्यं पश्याः इत्यत्र तु असमर्थसमासः भवति इत्युक्तं। सौत्रः सः असमर्थसमासः। दृढानयः सम्बन्धात् उदाहरणं तत्र साधितं। सूर्यं न पश्यन्ति इति असूर्यं पश्याः दाराः। एवञ्च ललाटं तापयति इति ललाटं तपः सूर्यः। ततः अग्रे उग्रं पश्येरम्मदपाणिं धमाश्च इति सूत्रं पठितं। प्रकृते उग्रं पश्य इरम्मद पाणिं धम एते त्रयः शब्दाः निपात्यन्ते इत्युक्तम्। उग्रमिति क्रियाविशेषणं भवति। तस्मिन् उपपदे दृशेः खश् निपात्यते। उग्रं पश्यति उग्रं पश्य। इरा उदकं भवति। तेन माद्यति दीप्यते अविन्धनत्वात् इति इरं मदो मेघज्योतिः इति च उदाहरणं तत्र दृष्टं। निपातनात् शन्न भवति इत्युक्तं। ततः पाणयः ध्मायन्ते अस्मिन् इति पाणिन्धमो अध्वा अन्धकाराद्यावृत्तः अन्धकाराद्यावृतित्यर्थः इति तत्र उक्तं। तत्र हि सर्पाद्यपनोदनाय पाणयः शब्द्यन्ते इति च उक्तम्। ततः प्रियवशेवदः खच् इति अग्रिमं सूत्रं पठितं। प्रियवश इति कर्मण्युपपदे सति वदधातोः खच् इति प्रत्ययः भवति। अत्र खशा एव सिद्धे खचः प्रयोगस्तु गमधातोः अन्यत्रापि तत्र खजविधानाय प्रत्ययः उक्तः वर्तते। नाम गमेः सुविवाच्यः इति अत्र अस्मिन् सूत्रे खजविधानमेव तस्य उत्पादकं भवति इति अग्रे अस्माभिः पठितं। प्रियं वदः वशं वदः इति उदाहरणं साधितं। गमेः सुविवाच्यः इत्यत्र मितङ्गमो हस्ति इति साधितं। विहाय सः विहितिवाच्यं खच्चडिद्वा वाच्यः इति वार्तिकद्वयेन विहङ्गः विहङ्गमः इति अपि उदाहरणद्वयं साधितं। गमेः सुविवाच्यः इत्येतस्य इतोपि उदाहरणद्वयं दृष्टं। तद् भुजङ्गः भुजङ्गमः इति।
ततः द्विषत्परयोस्तावेः इति सूत्रम् अस्माभिः पठितं। द्विषत् अपि च पर अनयोः उपपदयोः तापेः खच् प्रत्ययः भवति ण्यन्तात् तापेः। खचि ह्रस्वः इति पठितं। खच् परे णौ उपधायाः ह्रस्वः स्यात् इति सूत्रस्य अर्थः दृष्टः। द्विषन्तं परं वा तापयति इति द्विषन्तपः परं तपः। द्विषती तपः इति तु न भवति, द्विषती ताप इत्येव भवति। कुतः? प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इत्यस्याः परिभाषायाः घटघटीग्रहणालिङ्गात् अनित्यत्वं भवति। नाम तत्र शक्तिलाङ्गलाङ्कुशतोमरयष्टिघटघटीषु ग्रहेरूपसङ्ख्यानम् इति यद्वार्तिकं पठितं, तत्र लिङ्गविशिष्टपरिभाषयैव सिद्धे घटीशब्दग्रहणं ज्ञापयति यत् लिङ्गविशिष्टपरिभाषा तावत् अनित्या अस्ति इति पठितम्। ततः अग्रे सूत्रम् अस्माभिः पठितं। खच् तत्र वाचियमो व्रतेति, वाक् शब्दे उपपदे यमेः खच् स्याद् व्रते गम्ये इति अर्थः पठितः। तत्र वाचञ्यम इति उदाहरणे अमन्तत्वनिपातनपरकं षष्ठं सूत्रं पठितं। वाचञ्यमपुरन्दरवूच इति समीचीनं। तत्र वाक्पुरोः अमन्तत्वं निपात्यते इत्युक्तम्। अमन्तत्वे सति गतसूत्रेण खचि च सति वाचञ्यमो मौनव्रती इति उदाहरणम् अस्माभिः साधितं। तत्रुक्तं व्रते किम् अशक्त्यादिना वाचन् यच्छति इति वाग्यामः इति प्रत्युदाहरणं पठितं। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। परन्तप इति परशत्रुः ननु लिङ्गविशिष्टपरिभाषया द्विषतीशब्देऽप्युपपदे तापेः खचि द्विषती तप इति स्यात्। द्विषती ताप इति इत्यण्णन्तन्न स्यात् इत्यत आह। घटघटीति शक्तिलाङ्गलाङ्कुश यष्टितोमरघटघटीधनुषु ग्रहेरूपसङ्ख्यानम् इत्यत्र घटग्रहणेनैव लिङ्गविशिष्टपरिभाषया घटीशब्दस्यापि सिद्धे पुनर्घटीग्रहणाद् लिङ्गविशिष्टपरिभाषा अनित्या इति विज्ञायते इत्यर्थः। उपपदविधौ लिङ्गविशिष्टपरिभाषा नेति ज्ञापसूत्रे भाष्यात् चेत्यपि द्रष्टव्यं। वाचियमो व्रते इत्यादि वक्तव्यं। वाचञ्यमपुरन्दरवूच वाक्पुरोरिति वाचं यच्छति इति पुरन्दारयतीति च विग्रहे यमेरदारेश्च खच् सुपो लुकि वाच यम पुरदार इति स्थिते वाक्पुरोरमन्तत्वं निपात्यतीत्यर्थः। द्विषदजन्तस्य इति मुमस्तु न प्रसक्तिः इति एतावत् पर्यन्तः च व्याख्याभागः अस्माभिः गते पाठे पठितः अभूत्। अधुना तावत् पूर्वकृदन्त अयञ्च अतीतः पाठः, एकादशः पाठः पूर्वकृदन्तप्रकरणस्य आसीत्। अधुना तावत् पूर्वकृदन्तप्रकरणस्य द्वादशः पाठः अस्माकं क्रमे अत्र आरब्धो भवति। समीचीनं। तत्र वाचञ्यमपुरन्दरवूच इत्येतस्मिन् सूत्रे पुरन्दर इति शब्दविषये कश्चन विशेषः अग्रे पठनीयः वर्तते। एतेन तत्र अमन्तत्वं निपात्यते। परन्तु खच् इति प्रत्ययः सम्भवति वा? गतसूत्रेण तु न सम्भवति। अतः तदर्थं खच् प्रत्ययविधानार्थम् अग्रिमं सूत्रम् अधुना अस्माभिः प्रकृते पठनीयं वर्तते। समीचीनं। तत्र सूत्रं मूले व्याख्यायां च दृश्यते।
पूः सर्वयोर्दारिसहोः इति समीचीनं। तत्र पूः सर्वयोः इति सप्तमी विभक्तेः द्विवचनान्तं पदं भवति। दारिसहोः इति च षष्ठी विभक्तेः द्विवचनान्तं पदं भवति। व्याख्या कथं विग्रहः? दारिश्च सह च दारिसहौ तयोः दारिसहोः। व्याख्याता कथयति दारिसहोः इति पञ्चम्यर्थे षष्ठी। एषा पञ्चम्यर्थे षष्ठी वर्तते। सूत्रः स्पष्ट एव इति कृत्वा मूलेनोक्तः। व्याख्यात्रा तु स्पष्टतरार्थम् उच्यमानं वर्तते। कथयति पूर्वशब्दे सर्वशब्दे च कर्मवाचिन्युपपदे दारेः सहेश्च खजित्यर्थः। दारि इत्येतस्मात् सः इत्येतस्मात् च खच् प्रत्ययः भवति यथा संख्यमन्वयः। पुर इति उपपदं चेत् दारि इति ण्यन्तात् खच्, सर्व इति उपपदं चेत् सः इति धातोः खच् इति भावः। दारि इति ण्यन्तस्य ग्रहणं पुरन्दर इति मूले उक्तं खलु, पुरन्दारयति इति पुरन्दरः इति। एवं किल। पुर तत्र पुर इति उपपदे सति तत्र दारि इति ण्यन्तात् खच् इति। समीचीनं। ततः तत्र पुर दारि अ इति आयाति। खचि ह्रस्वः इत्यनेन ह्रस्वः। पुर नाम दकारोत्तरवर्तीयः आकारः, तस्य ह्रस्वः। पुर दरि अ णेर्लोपः। पुर इति रेफान्तत्वं। पुर दर अ पुरदर इति आयातं। पुरदर इति आयातं। ततः गतसूत्रं वाचञ्यमपुरन्दरौ च इति पुरशब्दस्य अमन्तत्वेन निपातनं क्रियते। पुरं दर मकारस्य स्थाने अनुस्वारः, तस्य च परसवर्णत्वेन नकारः लभ्यते। पुरन्दरा विभक्तिकार्ये कृते पुरन्दरः इति रूपं सिद्धं भवति इति भावः। पुरः विदारणं यः करोति, दारणं यः करोति। ततः अग्रे कथयति सर्वं सहः। अत्र अस्ति खलु सर्वं सहते इति विग्रहः। सर्व इति उपपदे सह धातोः खचि सति खचि परतः अरुर्द्विषदजन्तस्य मुम् इत्यनेन मुमागमे तस्य अनुस्वारे च सति सर्वं सह सर्वं सह विभक्तिकार्ये कृते सर्वं सहः इति प्रयोगः अत्र सिद्धो भवति इति भावः। व्याख्याता किं कथयति? पुरन्दारयति इति विग्रहे दारेः खचिणिलोपे खचिरस्व इति उपधारस्वे सुपूर्वविवाचं यमपुरन्दरौ च इति निपातनात् अमन्तत्वम्। अग्रे सर्वं सः इति विषयेन कथयन्नस्ति। अग्रे यः विशेषः उच्यमानः अस्ति तद् विषये कथयन्नस्ति। सर्वं सः इत्यत्र विशेषः नास्ति इति कृत्वा व्याख्याता त्यक्तवान्, नाम स्पष्ट एव विषयः इति कृत्वा। अस्तु, तत्र व्याख्याता अग्रे कथयति ननु संज्ञायां भ्रूतृवृजिधारि सहितपिदमः इत्येव सिद्धे। नाम तत्र सः धातुः पठितः अस्ति एव खलु। इत्येव सिद्धे सः धातोः इह ग्रहणं व्यर्थम् इत्यतः आह असंज्ञार्थम् इदम् असंज्ञार्थमिति मूले द्रष्टव्यम्। सहि ग्रहणम् असंज्ञार्थं नाम संज्ञायां भ्रूतृ इत्यादिनां तु संज्ञायां भवति, परन्तु असंज्ञायां गम्यमानायामपि भवतु तदर्थम् अत्र पूः सर्वयोर्दारिसहोः इत्यत्र सः इति धातोः ग्रहणं कृतं। परन्तु असंज्ञायाम् इदं सर्व इति उपपदे सत्येव इति भावः इति विशेषः। सम्यक् अग्रे कथयति भगे चेति। मूले पश्यामः।
तत्र वार्तिकम् अस्ति। भगे च दारेः इति काशिकायाम् इदं वर्तते। अग्रे च कथित इत्यादि स्पष्टम्। भगे च दारेः कः अर्थः कः नाम भग इति उपपदे सति दारि त्रिण्यन्तात् खच वक्तव्यः इति भावः। अतः भगं दारयति इति भगन्धरः इति भवति, रोगविशेषोऽपि भवति। नाम तद् गुदद्वारे एव भवति, अतः गुदस्य विदारणमेव करोति, अति कष्टं भवति। अर्शो रोगः इति उच्यते। अर्शः, अर्शो व्याधिः इति। सम्यक्। अतः प्रकृते तदेव भग इति उपपदे सति दारि एतस्मात् खचि सति, खचि ह्रस्वतेन ह्रस्वः भग इत्येतस्य मुमागमः अरुर्द्विषदजन्तस्य मुम् इत्यनेन अन्यत् कार्यं भगन्धर इति वदेव क्षन्तव्यः। पुरन्दर इति वदेव भगन्धर इति रूपं सिद्धं भवति। पुरन्दर इत्यत्र अमन्तत्वनिपातनप्रसङ्गः आसीत्, सः अत्र नास्ति इति अयं भेदस्तु द्रष्टव्यः एव। समीचीनम् इति अत्र उच्यते। अग्रे किमुच्यमानमस्ति तत् पश्यामः। बाहुलुकेन लब्धम् इदम् इत्याहुः। कृतो बहुलम् इति पूर्वम् अस्माभिः प्रतिपादितमस्ति खलु। कृतः अपि बहुलं प्रवर्तन्ते इति भावः। बाहुलुकसामर्थ्यात् भगे च दारेः इत्यपि लभ्यते। भगं दारयति इति भगन्धरः। बाहुलकेन लब्ध एव विषयः काशिकाकारेण उक्तः वर्तते इति भावः। सम्यक्। ततः अग्रे व्याख्याता तु अग्रिमादपि अग्रिमसूत्रस्य उदाहरणविषये चर्चां कुर्वन्नस्ति। अतः ततः पूर्वम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। सूत्रं भवति मूले प्रदत्तं वर्तते। सर्वकूलाभ्रकरीषेषु कषः इत्यस्ति। तत्र सर्वकूलाभ्रकरीषेषु इति सप्तम्यन्तं, सप्तमी विभक्तेः बहुवचनान्तं भवति। कषः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। समीचीनं। तत्र सर्वश्च कूलञ्च अभ्रञ्च करीषश्च सर्वकूलाभ्रकरीषाः इतरेतरयोगद्वन्द्वः भवति। कषः इति पञ्चम्यन्तम् इत्युक्तमेव। कर्मण्यण इत्यतः कर्मणि, सुपिस्थः इत्यतः सुपि, प्रियवशेवदः खच इत्यतः खच इति च अनुवर्तते। कोऽर्थः? सर्वादिषु उपपदेषु कषधातोः हिंसार्थकः अयं धातुः पूर्वं पठितः अस्माभिः। कषधातोः खच प्रत्ययः भवति। सर्वं कषः खलः। खलः नाम दुष्टः। सर्वं कषति इति सर्वं कषः सर्व उपपदे सते सर्व इति कर्मण्युपपदे सति कषधातोः खच प्रत्ययः मुमागमः अरुर्द्विषदजन्तस्य मुम् इत्यादिकं सर्वं भवति। सर्वं कषः इति सिद्ध्यति। कूलङ्कषा नदी। कूलं नाम तटप्रदेशविशेषः। तस्य तत् कूलं कषति, नाशयति। या सा नदी कूलङ्कषा अदन्तलक्षणं टाप् भवति। अभ्रङ्कषो वायुः। वायुः अभ्रस्य अर्थात् मेघस्य नाशं करोति इति भावः। अभ्रङ्कषः एषः वायुः। करीषङ्कषा वात्या। वात्या नाम झञ्झावातविशेषः। करीषङ्कषा नाम करीषविशेषं। करीषः नाम गोमयेन शुष्कगोमयविशेषः अग्निप्रज्वालनाय गृहेषु निर्मीयते यत् तत् तादृशं करीषं कषति, नाशयति।
एवं खलु सा का सा वात्या इति। करीशब्दः पुल्लिङ्गे शुष्कगोमयम् इति अमरे तत्र उच्यते इति विशेषः अस्मिन् सूत्रे भवति। सर्वत्र एषु पदेषु कषधातोः खच् मुमागमः तावदेव। स्त्रियाम् अदन्तलक्षणः टाप् एतावानेव विशेषः, अन्यत्र तु विषयः सरल एव। सर्वत्र सारल्यमिति कृत्वैव व्याख्यात्रापि इदं न व्याख्यातम्। अग्रिमं सूत्रं पश्यामः। मेघर्तिभयेषु कृञः इत्यस्ति। तत्र मेघर्तिभयेषु इति सप्तम्यन्तं, सप्तमी विभक्तेः बहुवचनान्तं भवति। कृञः इति च पञ्चम्यन्तं, पञ्चमी विभक्तेः बहुवचनान्तं भवति। तत्र मेघश्च ऋतिश्च भयञ्च मेघर्तिभयानि तेषु मेघर्तिभयेषु इतरेतरयोगद्वन्द्वः भवति। कर्मण्यण् इत्यतः कर्मणि सुपिस्तः इत्यतः सुपि प्रियवशपदः खच् इत्यतः खच् इति च अनुवर्तते। सूत्रार्थः स्पष्ट एव इति कृत्वा मूलेनोक्तं व्याख्यात्रापि नोच्यमानं वर्तते। मेघादिषु उपपदेषु सत्सु क्रिय डुक्रियकरणिति धातोः तत्र खच् प्रत्ययः भवति। मेघङ्करः मेघङ्करोति इति मेघङ्करः मेघ उपपदति कृ धातोः खच् अरुर्द्विषदजन्तस्य मुमित्तेन मुम् मेघ मकारस्य अनुस्वारः परसवर्णत्वेन ङकारः मेघङ्करः इति रूपं सिद्धं भवति। सम्यक्। ततः ऋतिङ्करः व्याख्याता कथयति ऋतिर्गमनम् इति अस्ति। अतः ऋतिङ्करोति अर्थात् गमनं करोति इति ऋतिङ्करः ऋगतौ इति धातुः खलु, तस्मात् क्तिनि ऋतिशब्दः सिद्धः भवति इति भावः। पूर्वदेव खच् मुम् इत्यादिकं सर्वं। भयङ्करः भयशब्दः अस्ति। भयङ्करोति इति भयङ्करः इति भवति खच्। तर्हि स्त्रियां किं भयङ्करा इति भवति। भयङ्करी इति केचन कथयन्ति, तत्तु न युज्यते। भयङ्करस्य पत्नी चेत् कदाचित् युज्येत, अन्यथा भयङ्करोति या सा तु भयङ्करा इत्येव। अत्र तन्नास्ति, मया एवं स्मरणं मम आगतम्, अतः उक्तम्। व्याख्याता अग्रे कथयति अभयङ्करशब्दं साधयितुमाह भयशब्देन तदन्तविधिरिति। भयशब्देन तदन्तविधिः अभयङ्करः कथयति अग्रे इदञ्च येन विधितदन्तस्य इत्यत्र भाष्ये स्पष्टं, नाम भाष्ये तथा प्रतिपादितं वर्तते इति भावः। तदन्तविधिः भवति। अतः अभयङ्करोति इति अभयङ्करः तदेव अभयम् इति उपपदे खचि मुमि अभयङ्करः इति प्रयोगः सिद्धः भवति इति भावः। सम्यक्। इदानीम् अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमं सूत्रम् ईषत् कथयति क्षेमप्रिय नाम इङ्गितं करोति। मूले पश्यामश्चेत् क्षेमप्रियमद्रेण च इति दृश्यते सूत्रं। क्षेमप्रियमद्रे इति सप्तमी विभक्तेः एकवचनम् अण इति प्रथमान्तं च इति अव्ययम्। तत्र क्षेमश्च प्रियश्च मद्रञ्च क्षेमप्रियमद्रम् एवं खलु। इतरेतरयोगद्वन्द्वः भवति तस्मिन् क्षेमप्रियमद्रे। क्षन्तव्यः, इतरेतरयोगद्वन्द्वः न, समाहारः अत्र भवति। ततः प्रकृते कर्मण्यण् इत्यतः कर्मणि सुपिस्तः इत्यतः सुपि प्रियवशेपदः खच् इत्यतः खच् इति च अनुवर्तते। मूले उक्तम् एषु क्रियोण् स्यात् चात् खच्। क्षेमादिषु उपपदेषु
तत्र कृ धातोः मेघर्ति भयेषु क्रियः इत्यतः क्रियः इति अनुवर्तते। कृ धातोः अणप्रत्ययः भवति। चात् खच् खच् अपि भवति, अणपि भवति खच् अपि भवति इति भावः। चकारात् खचः अत्र समुच्चयः अथवा ग्रहणं क्रियते इति भावः। एवं खलु इति विशेषः। ततः अग्रे उच्यते उदाह्रियते क्षेमङ्करः। क्षेमं करोति इति क्षेमङ्करः इति खचः पक्षे, अणः पक्षे क्षेमकारः। क्षेमं करोति क्षेमकारो भवति। अणः पक्षे मुमः प्रसङ्गस्तु नास्ति, खिदन्तपरकत्वाभावात्। क्षेमङ्करः इत्यत्र तु मुं भवत्येव खिदन्तपरकत्वात्। प्रिय उपपदे प्रियङ्करोति इति प्रियङ्करः, प्रियङ्करोति प्रियकारः, रूपद्वयमपि। एवं खलु। मद्रः अर्थात् कल्याणं। मद्रं करोति मद्रङ्करः खचः पक्षे। मद्रं करोति मद्रकारः इत्यपि खचः पक्षे। सम्यक् इति अस्ति अत्रत्यः कश्चन विशेषः। अग्रे व्याख्याता कथयति ननु क्षेमप्रियमद्रे वा इति खचो विकल्पविधौ खजभावे कर्मण्यण इत्यस्य सिद्धत्वात् अणग्रहणं व्यर्थमित्यतः आह वेतिवाच्ये। मूले पश्य। वेतिवाच्ये अणग्रहणं हेत्वादिषु टोमा भूत् इति। नाम क्रियहेतुताच्छील्यानुलोमेषु इत्यतः हेत्वादिषु अर्थेषु गम्यमाने क्रियः प्रकृते टः मा भूत्। एतदर्थं प्रकृते विशेषेण अणपठितः इति भावः। तदेव व्याख्याता कथयति हेत्वादिष्विति क्रियो हेतुताच्छील्यानुलोमेषु इति विहित इत्यर्थः। कथं तर्हि इति अग्रे कथयति कथं तर्हि अल्पारम्भः क्षेमकरः इति प्रत्ययान्तं दृश्यते खलु अथवा स्यात् खलु इति उच्यते खलु। वा न वा। व्याख्याता कथयति क्रियो हेतुताच्छील्यानुलोमेषु इति अणाबाधात् क्षेमकार इति भवितव्यं। वा न वा। खचितु मुं स्यादिति इत्याक्षेपः। मुमि सति तु क्षेमङ्करः इति भवति। अल्पारम्भः क्षेमकरः इति प्रयोगः कथं सिद्ध्यति। समाधत्ते कर्मणः शेषत्वेति। मूले पश्यन्तु। कर्मणः शेषत्वविवक्षायां पचाद्यच् एतादृशी युक्तिः पूर्वमपि आश्रिता। कथयति तथा च कर्मोपपदाभावात् अणभावे चाच् अणभावे च अच् इति भावः। एवं खलु इति। क्षेमङ्करी इति तु गौरादित्वात् ङीषित्याहुः। तर्हि क्षेमङ्करी इति कथं। मुमः प्रसङ्गे तु खचः प्रसङ्गः अथवा खचः प्रसङ्गे मुमः प्रसङ्गः खचः खचि सति अदन्तत्वात् अदन्तलक्षणं टाप् खलु भवति। क्षेमङ्करी इति कुतः इत्येतत् गौरादिगणयन्त्रभावं कल्पयित्वा तत्र ङीषं केचन वदन्ति इति भावः। सम्यक् इति आहूनम् इति कथयन्ति केचन इति भावः। तर्हि क्षेमकरः इत्यपि कर्मणः शेषत्वविवक्षायां पचाद्यच अयं प्रयोगः साधितः। सम्यक् इति अत्रत्यः विशेषः। अग्रे आम् अस्मिन् सूत्रे तु एतावानेव विशेषो भवति। अग्रिमं सूत्रम् अधुना द्रष्टव्यम्। तत्र सूत्रमस्ति आशिते भुवः करणभावयोः इति। सम्यक् सूत्रे
तद् व्याख्यात्रापि ईषदेव इङ्गितं कृतमस्ति आशिते। आशिते इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। भुवः इति पञ्चम्यन्तं भवति। करणभावयोः इति सप्तम्यन्तं, सप्तमीविभक्तेः द्विवचनान्तं भवति। एवं खलु। तत्र प्रकृते करणभावयोः इति पठितं खलु, नाम करणार्थे भावार्थे च, अतः कर्मणि इत्येतस्य सम्बन्धः अत्र नास्ति। सुपिस्थः इत्यतः सुपि इति तु अनुवर्तते। प्रियवशेवदः खच् इत्यतः खच् इति अनुवर्तते, धातोः प्रत्ययः परश्च इति च अत्र लभ्यते। कः अर्थः इति चेत् आशित इति उपपदे सति करणभूतं तद् उपपदं भवेत्, अथवा तद् भावार्थकम् उपपदं भवेत्। समीचीनं। तर्हि तादृश आशित उपपदे सति करणे भावे च अर्थे भूधातोः खच् इति प्रत्ययः भवति। नैव मया पूर्वं सम्यक् नोक्तम्। आशित इति उपपदे सति भूधातोः खच् प्रत्ययः तत्र करणार्थे भावे च भवति इति भावः। एवं खलु। करणार्थे भावार्थे च गम्यमाने खच् प्रत्ययः भवति इति भावः। कर्तृर्थे न, कर्तरिकृत् इत्युक्तं खलु इति भावः। अस्तु, पश्यामः। आम्, अग्रे गच्छति। कर्णे उदाहरति आशितो भवत्यनेन। मूले सूत्रार्थः अपि उक्तः खलु, आशितशब्दे उपपदे भवतेः खच् करणभावयोः अर्थयोः इति भावः इति सूत्रार्थः। अस्तु, व्याख्यात्रा उदाहरणचर्चा आरब्धा खलु। किं कर्णे उदाहरति आशितो भवत्यनेनेति, एवं खलु। तत्र आम्, आशितः भवति अनेन, आशितं भवः ओदनः, एवं खलु वा न वा? आशितः अर्थात् भोजितः, एवं खलु। भुक्तं भवति अनेन इति आशितं भवः ओदनः, नाम अयम् ओदनः आशितं भवः वर्तते इति भावः। ओदनस्य विशेषणं भवति इदं। सम्यक्। अतः इदं तावत् करणार्थः अत्र विद्यमानः वर्तते। खचः करणार्थः अत्र भवति, यतः ओदनः आशितं भवः वर्तते। तर्हि प्रकृते आशित इति उपपदे सति भूधातोः खच् भवति, खचः अ अवशिष्यते। आशित भू अ, धातोः गुणः भवति, अवादेशः भवति आशित भव अ। अरुर्द्विषदजन्तस्य मुम् इत्यनेन मुमागमः भवति आशित म भव। मकारस्य अनुस्वारः परसवर्णत्वं च आशितं भवः इति प्रयोगः अत्र सिद्धः भवति। सम्यक्। ततः अग्रे कथयति भावे उदाहरति आशितस्य भवनमिति। आशितस्य भवनम् आशितं भवः। प्रकृते आशित इति उपपदे सति भूधातोः खच् प्रत्ययः भावे वर्तते, कर्तरि नास्ति इति भावः। सम्यक्। आशितं भवः, प्रक्रिया सर्वा पूर्वदेव, अर्थभेदः तावदेव। आशितस्य सत्ता इति भावः।
आशितः नाम तृप्तिविशेषः, तृप्तः इति वा। समीचीनम्। इति अयम् एतावान् विशेषः आशिते भुवः करणभावयोः इति सूत्रे भवति। अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति संज्ञायाम् इति उक्त्वा मूले सूत्रमस्ति संज्ञायां भ्रूतृवृजिधारिसहितपिदमः इति। संज्ञायाम् इति सप्तम्यन्तं भ्रूतृवृजिधारिसहितपिदमः इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। व्याख्याता कथयति खजिति शेषः, अग्रे च कथयति भ्रूतृवृजिधारिसहितपिदमि येषाम् अष्टादशानां समाहारद्वन्द्वात् पञ्चमी। एवं खलु। कोऽर्थः नाम संज्ञायां गम्यमानायां कर्मण्युपपदे, कर्मण्यण इत्यतः कर्मणित्यनं वर्तते, सुपि स्तः इत्यतः सुपि, प्रियवशेवदः खच् इत्यतः खच् धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। तर्हि प्रकृते कर्मण्युपपदे संज्ञायां गम्यमानायां भ्रूतृ इत्यादिभ्यः धातुभ्यः खच् प्रत्ययः वक्तव्यः इति सूत्रस्य अर्थः। तत्र उदाह्रियते विश्वं बिभर्ति इति विश्वम्भरः, क्रमशः एकमेकं धातुं स्वीकृत्य उदाहरन् अस्ति। भ्रूतृ जि धारिसहितपिदमि, एते अष्टौ धातवः सन्ति खलु, अतः अष्टौ उदाहरणानि भवन्ति। एवं खलु। तत्र विश्वं बिभर्ति इति विश्वम्भरः, भ्रिय पोषणे इति धातुः भवति, वयं जानीमः। अतः विश्व उपपदे कर्मण्युपपदे भृधातोः प्रकृतसूत्रेण संज्ञायां गम्यमानायां विष्णोः नामान्तरं भवति खलु, ईश्वरस्य नामान्तरं भवति, संज्ञा अस्ति इति कृत्वा खच् धातोः गुणः मुमागमः अरुर्दिशदजन्तस्य मुम्, विश्वमभर मकारस्य अनुस्वारः परसवर्णत्वं च भवति। विश्वं भर विभक्तिकार्ये कृते विश्वम्भरः इति प्रयोगः तत्र सिद्धः भवति। स्त्रीत्वविवक्षायां तु विश्वम्भरा इति शक्तेः नाम विशेषः अयं भवति, नाम संज्ञा अत्र भवति इति भावः। सम्यक्। ततः तृ इति अस्ति अग्रिमः धातुः, तृ प्लवनसन्तरणयोः इति धातुं च वयं सुष्ठु जानीमः। रथन्तरं साम इत्यस्ति। पृथिव्याः नाम विश्वम्भरा इत्यपि भवति कोशादिषु। अस्तु, रथन्तरं साम इत्यत्र पश्यामः। तत्र सामवेदभागविशेषस्य एषा संज्ञा रथन्तरम् इति। तर्हि रथेन तरति इति विग्रहः कर्तव्यः। अत्र कर्मणि कर्मोपपदं तु न भवति अत्र, अतः सर्वत्र कर्मणि इति सम्बध्यते एव इति नास्ति। तर्हि रथ इति उपपदे सति तृ प्लवनसन्तरणयोः प्रकृतसूत्रेण खच् संज्ञायां भ्रूतृ इत्यादिना धातोः गुणः रपरसन् प्रवर्तते। तर अ रथ इत्येतस्य मुमागमः रथम् तर अनुस्वारः परसवर्णत्वं च, रथन्तर विभक्तिकार्ये कृते रथन्तरः इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रे व्याख्याता कथे व्याख्यात्र किमपि उच्यमानमस्ति वा? आम्, अस्ति। विश्वम्भर विष्णोरियं संज्ञा विश्वम्भरेति पृथिव्याः संज्ञा इयं रथन्तरमिति तृधातोः खच् रथेन तरतृत्वस्य सामविशेषे असम्भवादाः इहेति। मूले इह रथेन तरति
इति व्युत्पत्तिमात्रं, नाम केवलं व्युत्पत्तिः केवला प्रदर्श्यते अत्र, न त्ववयवार्थानाम् अवयवार्थानुगमः, नाम अवयवार्थाः अत्र नानुगम्यन्ते, नाम सामविशेषे अयं शब्दः रूढः तावदेव इति। अग्रिमः धातुः कः? वृ धातुः। व्याख्यात्र किमुक्तम्? इहेति वृ अस्तु तज्जातम्। अग्रे वृधातोरुदाहरति। वर्णे इति धातुः भवति खलु, तत्र उदाह्रियते। पतिं वरा कन्या। कथं विग्रहः? पतिं वृणुते इति विग्रहः द्रष्टव्यः। तर्हि पति इति उपपदे सति वृधातोः अत्र खच् प्रत्ययः प्रकृतसूत्रेण संज्ञायां भृतृ इत्यादिना। पति वृ खच् एवं किल। ततः प्रकृते अत्र पतिवर इति स्थितौ अरुर्द्विषदजन्तस्य मुम् अजन्तत्वमस्ति खलु पतिशब्दस्यापि, अतः मुमागमः भवति। पति म वर मकारस्य अनुस्वारः, पतिं वर अदन्तलक्षणे टापि सति पतिं वरा इति रूपं सिद्धं भवति। सम्यक्। अग्रे जी धातुः अस्ति, तस्य उदाहरणं तस्य उदाह्रियते। शत्रुञ्जयो हस्ति। व्याख्याता कथयति शत्रुञ्जयति जिधातोः खच्। सम्यक्। शत्रुञ्जयति जिधातोः खचि। अन्यां प्रक्रियां वयं जानीमः। अतः शत्रुञ्जयः इति अत्र उदाहरणं सिद्धं भवति। धातोः गुणः भवति खचि, अयादेशः भवति, तत्सर्वं जानीमः। अग्रे धारी इति अस्ति, ऋण्यन्तः धातुः। व्याख्याता गते धारी इति ऋण्यन्तग्रहणं तस्य उदाहरति। युगन्धर युगन्धरः पर्वतः खलु। युगन्धारयति इति विग्रहे युग इति कर्मण्युपपदे धारी इत्येतस्मात् ऋण्यन्तात् खच् प्रत्ययः। खचि ह्रस्व इत्यनेन धकारोत्तरवर्तिनः आकारस्य ह्रस्वहणेर्णिटि। युगधर युगधर अरुर्द्विषदजन्तस्य मुम् इत्यनेन मुमागमः। मकारस्य अनुस्वारः अनुस्वारस्य च परसवर्णत्वेन नकारः युगन्धर इति रूपं सिद्धं भवति। व्याख्यातापि कथयनस्ति युगन्धारयति इति विग्रहः खचिरस्व इति उपपदः ह्रस्वहणिलोपः इति भावः। धारी इति धातु ऋण्यन्तात् धातोः अग्रे धातुः वर्तते सहि। सहि इत्येतस्य तु इकानिर्देशः कृतः वर्तते। शत्रुं सह इति, शत्रून् सहते इति विग्रहः व्याख्याता कथयति ह्रस्वादिपूर्ववत्। तर्हि अयमपि ह्रस्वादिपूर्ववत् इत्येतस्य कथनेन किम् एतेन उच्यमानमस्ति नाम सहि इत्यपि ण्यन्तः अस्ति। ण्यन्तः चेत् तर्हि साहि इति कुतो न उक्तं? किं घटादिः वा अयं धातुः? द्रष्टव्यम्। अण्यन्तः स्वीक्रियते तर्हि तु शत्रुन् सहते इति स्पष्टमेव अस्ति खलु। तदा चेत् ह्रस्वादिकं वक्तुम् अपेक्षा नास्ति। शत्रु उपपदे कर्मण्युपपदे सह धातोः अचि सति शत्रु सह, ततः मुमागमे सति तस्य अनुस्वारे च सति शत्रुं सह विभक्तिकार्ये कृते शत्रुं सह इति प्रयोगः तत्र सिद्धो भवति। सम्यक्। अग्रे शत्रुं तप इति। तप धातुः अस्ति खलु, अग्रे तपि इति अस्ति। शत्रून् तपति इति विग्रहः, अस्यापि एकैव निर्देशः इति अहं चिन्तयामि। शत्रुं तपति एवं खलु। खचि सति मुमागमे च सति शत्रुं तपः विभक्तिकार्ये च सति विभक्तिकार्ये च कृते शत्रुं तप इति उदाहरणम् अत्र सिद्धं भवति इत्यर्थः।
समीचीनम्। अस्तु, अग्रे कः विशेषः इति पश्यामः। कः धातुः अग्रे? दमधातुः। अरिन्दमः इति कथयति। दमिशमनायां, तत्र व्याख्याता किमपि कथयति वा? अरिन्दम अरिषु निग्रहविषये शमयति इत्यर्थः। दमिः शमनायाम् इति। दमु उपशमे इति धातुपाठे उपशमशब्दे शमेर्ण्यन्तात् घञ्, तथा च दाम्यति इत्यस्य इत्यर्थाश्रयणात् सकर्मकत्वमिति माधवादिमते सकर्मकोऽयमित्यर्थः। अस्तु अस्तु। दमिः शमनायां तेन सकर्मकत्युक्तं, मतान्तरे तु अन्तर्भावितृण्यर्थोऽयं दमिः, अन्तर्भावितृण्यर्थोऽत्र दमिः इति उच्यते। व्याख्याता कथयति मतान्तरे इत्युक्ते शम उपशमे इति उपशमार्थस्य दमेरकर्मकत्वादिति हरदत्तादिभिरुक्तमित्यर्थः। तत्र चेत् अन्तर्भाविनर्थः एव अत्र ग्राह्यः इति भावः। अस्तु, तर्हि तत्र अरिन्दमति इति विग्रहे तत्र अरि दम दम् इति भवति। खच् प्रत्ययः मुमागमः अरिम दम मस्य अनुस्वारः परसवर्णम् अरिन्दम विभक्तिकारे कृते अरिन्दमः इति प्रयोगः सिद्धः भवति। सम्यक् इति अत्रत्यः कश्चन विशेषः भवति। ततः अग्रिमं सूत्रम् अधुना पठामः। अस्मिन् सूत्रे तु एतावानेव विशेषः। मूले व्याख्यायां च सूत्रं दृश्यते गमश्च। गमः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं। संज्ञायां भृतृ वृजिधारि सहितपिदमः एतस्मात् संज्ञायाम् इत्यनुवर्तते। कर्मण्यनित्यतः कर्मणि, सुपिस्तः इत्यतः सुपि, प्रियवशेवतः खच् इत्यतः खच्, धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति संज्ञायां खज् इति शेषः। संज्ञायां खज् इति शेषः सुतङ्गमः, एवं खलु? तर्हि सुतङ्गमः इति कस्यचित् संज्ञा वा इति द्रष्टव्यम्। तत्र कोशादिषु द्रष्टव्यम् अथवा ऐतिह्यं प्रकृते द्रष्टव्यम्, यत् कस्य इदं नाम अथवा कस्य एषा संज्ञा स्यात् इति। अस्तु, स्यात् कश्चन ऐतिह्यमेव अत्र प्रमाणं। कोशे तु सद्यः न दृश्यते भवतु। तर्हि सुतं गच्छति इति विग्रहः, एवं खलु? अतः सुतं गच्छति इति विग्रहे सुत उपपदे गमधातोः खचि मुमि अनुस्वारे परसवर्णे विभक्तिकार्ये च सुतङ्गम् इति रूपं सिद्धं भवति। समीचीनम्। इति अत्र विशेषः कश्चन भवति। तत्र सौतङ्गमिः इति अपि श्रूयते इतिहासे, अतः तदपि द्रष्टव्यं। तदर्थमेव कदाचित् तत्र संज्ञायाम् इति उक्तं वा, अथवा परन्तु सौतङ्गमिः इति चेत् तर्हि सुतङ्गमः अपि कश्चन भवत्येव खलु। अस्तु, भवतु। व्याख्यादिषु तु तथा नैव दृश्यते। भवतु, अस्मिन् सूत्रे एतावानेव विशेषः भवति। अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति अन्तात्यन्त। मूले पश्यामश्चेत् अन्तात्यन्ताद्धदूरपारसर्वानन्ते षुडः इति। सम्यक्। तत्र अन्तात्यन्ताद्धदूरपारसर्वानन्तेषु इति सप्तम्यन्तं पदं भवति। सम्यक्। डः इति प्रथमान्तं भवति। व्याख्याता तु कथयति इत्यादि व्यक्तं
एतद् मूले एव उक्तं वर्तते, अत्र किमपि विशेषेण वक्तव्यम् इति नास्ति। सम्यक्। तर्हि प्रथमपदे अत्र इतरेतरयोगद्वन्द्वः भवति। अन्तश्च अत्यन्तश्च अध्वा च दूरञ्च पारञ्च सर्वश्च अनन्तश्च अन्तात्यन्ताध्वदूरपारसर्वानन्ताः तेषु अन्तात्यन्ताध्वदूरपारसर्वानन्तेषु इति तत्र सप्तम्यन्तं सप्तमीविभक्तेः बहुवचनान्तमिदं रूपं भवति। समीचीनम्। कर्मण्यण् इत्यतः कर्मणि सुपिस्थः इत्यतः सुपि धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। कः सूत्रार्थः इति चेत् अन्तादिषु उपपदेषु सत्सु गमश्च इत्यतः गमः इत्यपि अनुवर्तते। गमेः डः स्यात् व्याख्यायां तत्र मूले एव उच्यमानमस्ति खलु संज्ञायाम् इति निवृत्तं। संज्ञायाम् इत्येतस्य तत्र प्रवृत्तिः न भवति। तर्हि एषु उपपदेषु गमेः डः स्यात्, डप् प्रत्ययो भवति इति भावः। सम्यक्। अग्रे कथयति मूले डित्तु सामर्थ्यात् अभस्यापि टेर्लोपः, तत्तु वयं जानीमः। न्यायः असकृतश्रुतः वर्तते इति भावः। ततः अग्रे कथयति अन्तं गच्छतीत्यन्तक इत्यादि। अन्तं गच्छति इति अन्तकः। अन्त इति उपपदे गमधातोः डप् प्रत्ययः टेर् लोपे सति ग इत्येव अवशिष्यते। अन्त ग अ अयं डप् प्रत्ययः, अतः मुमः प्रसङ्गः तु अधुना अत्र नास्ति। अन्तगः। समीचीनम्। अग्रिमः शब्दः भवति सूत्रे अत्यन्त इति शब्दः। अत्यन्तं गच्छति इति अत्यन्तगः। अग्रिमः शब्दः भवति अध्वन् इति। अध्वानं गच्छति इति अध्वगः, न लोपः द्रष्टव्यः। अग्रिमः शब्दः भवति दूरशब्दः। दूरं गच्छति दूरगः। अग्रिमः शब्दः भवति पार इति। पारं गच्छति पारगः। अग्रिमः शब्दः भवति सर्वशब्दः। सर्वं गच्छति सर्वगः। अन्तिमः शब्दः भवति अनन्तः। अनन्तं गच्छति इति अनन्तकः। एतानि उदाहरणानि अन्यानि च अत्र भवन्ति। सर्वेषु विषयः समान एव वर्तते। प्रक्रियागतविशेषः प्रथम उदाहरणवदेव भवति। सर्वत्र डित्तुसामर्थ्यादभस्यापि टेर्लोपः इति अत्र सर्वत्रापि अस्माभिः ज्ञेयः। सम्यक्। ततः अग्रे अत्र वार्तिकम् अस्ति। व्याख्याता इङ्गितं करोति सर्वत्र पन्नयोरिति। मूले पश्यामश्चेत् सर्वत्र पन्नयोरुपसङ्ख्यानं नाम सूत्रे सर्वत्र इति शब्दस्य पन्न इति शब्दस्यापि उपसङ्ख्यानं कथनं कर्तव्यम् इति भावः। सम्यक्। व्याख्याता कृते सर्वत्र शब्दे पन्नशब्दे चोपपदे गमेर्डस्योपसङ्ख्यानम् इत्यर्थः। सर्वत्र गच्छति इति सर्वत्रगः। पन्नम् अर्थात् पतितं, पतितः सन् गच्छति इति पन्नगः। कथयति पन्नमिति पद्यतेः क्तान्तं क्रियाविशेषणं। न पदगतौ इति धातोः कतान्तं रूपं भवति। किं पन्नम् अर्धाभ्यां निष्ठातो पूर्वस्य इति उभयत्र नत्वं भवति। क्रियाविशेषणं भवति। अतः पन्नं गच्छति इति पन्नगः। तस्य अर्थः उक्तः वर्तते पतितं नाम अधोमुखः सन् पतितः सन् गच्छति यः कः सर्पः इति भावः। पतितः सन् गच्छति अग्रे इति भावः। पतित इव गच्छन्नस्ति इति दृश्यते इति भावः। पतितः नाम गतिं प्राप्तः। पतुल् गतौ इति खलु। इति
एतावान् विशेषः अत्र अस्मिन् वार्तिके भवति। अग्रे गच्छति उरस इति वार्तिकमस्ति मूले किम् उरसोलोपश्च एवं खलु। कोऽर्थः व्याख्याता कथयति उरसि उपपदे गमेर्डः उरशब्दान्तस्य लोपश्च इति वक्तव्यं। तर्हि उरस् इत्यत्र यः सकारः तस्य लोपः भवति इति भावः। अपि च डप् प्रत्ययः उरसा गच्छति इति ओरगः। तर्हि उरस् इति उपपदे सति गम धातोः डप् प्रत्ययः उरस् इत्येतस्य सकारस्य च लोपः उरगम् अ तिलोपः उरग अ उरग विभक्तिकार्ये उरगः इति प्रयोगः अत्र सिद्धः भवति। सम्यक्। व्याख्याता किमपि कथयति वा नैव। अग्रिमं वार्तिकं प्रति इङ्गितं करोति सुदूरोरिति मूले द्रष्टव्यम् इदं वार्तिकं किं सुदूरोरधिकरणे। कोऽर्थः कथयति व्याख्याता सुदुर् अनयोः उपपदयोः गमेः डः स्यात् अधिकरणे वाच्यत्यर्थः। नाम अत्र कर्तृर्थेन अधिकरणार्थे अयं डप् प्रत्ययः वक्तव्यः। सु अपि च दुर् इति उपपदे सति गम् धातुः। सुखेन गच्छति इति सुगः सुखेन गच्छति अत्र इति सुगः एवं खलु। नाम स्थानविशेषः मार्गविशेषः वा तस्य विशेषणमिदं सुगः। दुःखेन एवं खलु अथवा कष्टेन गच्छति इति दुर्गः। तर्हि अत्र दुर् इति उपपदे सति गम् धातोः डप् प्रत्ययः अधिकरणार्थे दुष्करतया गच्छति अत्र इति विग्रहः कर्तव्यः। दुर् गम् ड डितु सामर्थ्यादभस्यापिटेर्लोपे लोपः दुर्ग दुर्ग सुप्रत्ययः सस्य ऋतुविसर्गति दुर्गः इति रूपं सिद्धं भवति। सुगः दुर्गः इति एतद्वार्तिकगतः विशेषः अत्र भवति। अग्रे वार्तिकं व्याख्यात्रा इङ्गितं क्रियते अन्यत्रापि दृश्यते इति मूले पश्यामश्चेत् अन्यत्रापि दृश्यत इति वक्तव्यम्। अन्येषु अपि उपपदेषु अन्येभ्योऽपि धातुभ्यः डः दृश्यते एवं खलु इति अस्ति। उदाहरणं तु प्रकृते तत्र ग्रामगः इति प्रदत्तं वर्तते। अन्येभ्यः धातुभ्यः इति द्रष्टव्यं। ग्रामगः इत्यत्र धातुस्तु गम् इत्येव वर्तते। ग्रामं गच्छति इति ग्रामगः ग्रामोपपदे सति गम् धातोः प्रत्यये सति ग्रामगः इति सिद्ध्यति। अग्रे व्याख्याता किं कथयति पश्यामः। अनेनैव सिद्धे सर्वत्र पन्नयो इत्यादि प्रपञ्चार्थमेव एवं खलु। नाम सर्वत्र पन्नयोरुपसङ्ख्यानो इति प्रपञ्चनार्थनमेव नाम अन्येभ्यो दृश्यते इत्यनेनैव खलु सिद्ध्यति इति भावः। कथयति एवञ्च सप्तम्यां जनेर्डः इत्यत्रापि अन्येष्वपि दृश्यते इति प्रपञ्चार्थमेव तत्रापि अन्येष्वपि दृश्यते इति पठिष्यते तदपि प्रपञ्चार्थमेव इति भावः। सम्यक् इति। अग्रे अत्र वार्तिकान्तरं पठ्यते। व्याख्याता इङ्गितं करोति डे चेति मूले पश्यामश्चेत् डे च विहायसो विहादेशो वक्तव्यः। कोऽर्थः विहायसः विहः इत्युक्तस्य खजविषयत्वात् इदं वचनम्। अर्थः कः। डे च नाम डप् प्रत्यये परतः विहायसशब्दस्य विहादेशः वक्तव्यः एवं खलु। विहायस इति उपपदे गम् धातोः डप् प्रत्यये परतः विहायस इति शब्दस्य स्थाने विह इति आदेशः वक्तव्यः इति भावः। अत्र व्याख्यात्रा किमुक्तं विहायसः विह इत्युक्तस्य खजविषयत्वात् इदं वचनं। तत्र विहङ्गः इति साधितम् अत्र विहग इति साधनीयमिति खचितु मुमि विहङ्गमिति रूपं। सम्यक्। तर्हि प्रकृते कथं विग्रहः विहायसा गच्छति इत्येव। सम्यक्। अतः विहायस इति उपपदे अन्यत्रापि दृश्यते वक्तव्यम् इत्यनेन नाम गतवार्तिकेन डप् प्रत्ययः यतत्र उक्तं खलु व्याख्यात्रा अन्याभ्यः प्रकृतिभ्यः
नाम अन्येषु उपपदेषु अन्येभ्यः च धातुभ्यः, धातुस्तु अत्र गम् एव वर्तते, परन्तु अन्येभ्यः अन्येषु उपपदेषु तत्सु अत्र विहायस् इति उपपदं वर्तते। विहायस् गम् डप् प्रत्ययः तिलोपः, विहायस् इत्येतस्य च विहादेशः, विहग विहग सुप्रत्यये सति विहगः इति रूपं सिद्धं भवति। तत्र पक्ष्यर्थे विहगः, विहङ्गमः, विहङ्गः एते सर्वेपि प्रयोगाः भवन्ति इति एतावान् विशेषः अस्मिन् वार्तिके भवति। अग्रिमं वार्तिकमादाय अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे पूर्वकृदन्तप्रकरणस्यास्य अयं 12 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।